ईपीजी पाठशालायाम् अत्र समुपस्थितानां समेषां स्वागतं सुस्वागतम् अभिनंदनं च। मम नाम डॉक्टर विष्णुपद महापात्र। अहम श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य न्यायवैशेषिक विभागे सह आचार्य पदेन कार्यरतो अस्मि। मत्कृते निर्धारित पाठ्य विषय विद्यते न्याय सिद्धांत मुक्तावल्याः अनुमान खंडः। तत्र अनुमान खंडे पूर्वं तु अस्माभिः पाठितः अनुमितेः स्वरूपं, परामर्शस्य स्वरूपं, पूर्वपक्ष व्याप्तेः स्वरूपं, सिद्धांत व्याप्ति लक्षण विचारः, पक्षता स्वरूपम, हेत्वाभास सामान्य लक्षण विचार एतद् विषयम् आधारीकृत्य अस्माभिः अत्र अध्यापितः। तत्र हेत्वाभास जे भेदाः सन्ति तत्र मतविशेषोऽपि दृश्यते। केषाञ्चिन्मते हेत्वाभासः त्रिविधः, केषाञ्चिन्मते च हेत्वाभासः चतुर्विधः, परंतु न्यायमते हेत्वाभासः पंचविधः भवति इति जो ही न्याय सिद्धांत विद्यते तम न्याय सिद्धांतम अनुसृत्य अद्य विचारः अत्र उपस्थाप्यते। तत्र व्याप्ति पक्षधर्मतावत्वं सद्धेतुत्वं भवति इति सद्धेतुर्लक्षणं भवति। व्याप्ति पक्षधर्मतारहितत्वम् असद्धेतुत्वम्। स एव असद्धेतु हेत्वाभास पदवाच्य भवति इति नैयायिकानाम् अभिमतम्। तस्य हेत्वाभासस्य व्युत्पत्तिद्वयमपि अस्माभिः पूर्वपाठ्य प्रसंगे अत्र तत्स्वरूपमपि उपस्थापितम्। परन्तु हेत्वाभासस्य पंचविधत्वम् अस्ति न वा इति जिज्ञासायाम् अत्र हेत्वाभास भेद उपस्थाप्यते। तत्र यद् विषयकत्वेन ज्ञानस्य अनुमिति प्रतिबंधकत्वं तत्त्वम् इति यद् मुक्तावलिकारै विश्वनाथ पंचानन भट्टाचार्यैः मुक्तावल्यां हेत्वाभासस्य लक्षणं कृतं तत्पूर्वं हेत्वाभास निरूपण प्रसंगे तहि आदौ कारिकामुखेन प्रतिज्ञातम् अनेकान्तो विरुद्धश्च अप्यसिद्ध प्रतिपक्षितः कालात्तया पदिष्टश्च हेत्वाभासास्तु पंचधा। एतेन ज्ञायते एतेषां नैयेपि हेत्वाभासः पंचविधो भवति। परन्तु तत्र दार्शनिकानां तत्र मतभेद दृश्यते। तत्र काश्यपमते तु असिद्ध विरुद्ध संदिग्ध इति भेदात् हेत्वाभासः त्रिविधः। प्रशस्त पादाचार्य मते तु अनध्यवसितम् आहत्य हेत्वाभासः चतुर्विधः। अर्थात प्रशस्त पादाचार्य मते असिद्ध विरुद्ध संदिग्ध अनध्यवसितश्चेति हेत्वाभासः चतुर्विधः। तमेव पक्षं न्यायलीलावतीकारे वल्लभाचार्यैरपि अंगीकृतं। तत्र सप्तपदार्थ्यां शिवादित्यैः हेत्वाभासस्य षड्विधत्वं प्रतिपादितं। तेषां मते तु अनैकान्तिकः, विरुद्धः, असिद्धः, सत्प्रतिपक्षितः, बाधितः, अनध्यवसितः च इति भेदात् हेत्वाभासः षड्विधः। तमैव मतम् अभ्युपेत्य न्यायसारकारैः एकदेशिभिः आचार्यैः भासर्वज्ञैः तथैव
तत् न्यायसार ग्रंथे हेत्वाभासस्य षड्विधत्वं प्रतिपादितम्। परंतु न्याय सिद्धांते हेत्वाभासः पंचविधो भवति। तत्र सूत्रकारैरपि सूत्रितं सभ्यविचार विरुद्ध प्रकरणसमः साध्यसमः कालातीता पंच हेत्वाभासः। अर्थात सभ्यविचारः विरुद्धः प्रकरणसमः कालसमः कालात्ययापदिष्ट इति भेदात् हेत्वाभासानां पंचविधत्वं सूत्रकारै सूत्रमुखेन निर्दिष्टम्। तत्र प्रकरणसमपदेन सत्प्रतिपक्षितस्य एव ग्रहणं भवति। कालात्ययापदिष्टपदेन बाधितस्य ग्रहणं भवति। अर्थात कालात्ययापदिष्ट शब्दस्य अर्थो भवति बाधितः, प्रकरणसम शब्दस्य अर्थो भवति सत्प्रतिपक्षितः, साध्यसम पदस्य अर्थो भवति असिद्धः। तमेव अर्थम अभिप्रेत्य मुक्तावलिकारैः अर्थात कारिकावलिकारैः अनेकान्तो विरुद्धश्च अप्यसिद्ध प्रतिपक्षितः कालात्ययापदिष्टस्य हेत्वाभासास्तु पंचदा इति यत् प्रतिपादितं तेषामपि हेतुवत् आभासन्ते इति हेत्वाभासः इति व्युत्पत्तिम् आश्रित्यैव हेत्वाभासस्य विभागः तैः कृतः। अर्थात हेत्वाभास पदस्य व्युत्पत्तिद्वयं दृश्यते इति पूर्वम् अस्माभिः प्रतिपादितं। हेतुवद् आभासन्ते इति व्युत्पत्त्या दुष्टहेतवः अर्थो भवति। हेतुवद् आभासन्ते इति व्युत्पत्ति स्वीकारे हेत्वाभास पदस्य दुष्टहेतुपरत्वं स्वीक्रियते। हेतोः आभास इति व्युत्पत्ति स्वीकारे तु हेत्वाभास पदस्य हेतुदोषपरत्वं भवति इति आचार्याणाम् अभिमतं विद्यते। तत्र यदि दुष्टहेतुपरत्वं व्युत्पत्ति अस्माभिः स्वीक्रियते तदापि हेत्वाभासस्य पंचविधत्वं स्वीक्रियते। दुष्टपरत्वे अनैकान्तिकः, विरुद्धः, असिद्धः, सत्प्रतिपक्षः, बाधितश्च इति भेदात् हेत्वाभासस्य पंचविधत्वम् उपपद्यते। हेतो आभास इति व्युत्पत्त्या च हेत्वाभासस्य पंचविधत्वमपि प्रतिपत्तुं शक्यते। अर्थात व्यभिचारः, विरोधः, असिद्धि, सत्प्रतिपक्षः, बाधाश्च इति भेदात् हेत्वाभासस्य दोषपरत्वेपि पंचविधत्वं, दुष्टपरत्वेपि पंचविधत्वं व्युत्पत्तिवैचित्र्यात् अस्माभिः स्वीक्रियते। आदौ तु अस्माभिः हेत्वाभासस्य सामान्यलक्षणं प्रतिपादितम्। स च हेत्वाभासः कतिविधा इति जिज्ञासायां सूत्रकारैः यथा प्रतिपादितं तथैव अत्रापि कारिकावलिकारैः कारिकामुखेन प्रतिपादितं। दुष्टहेतुपरत्वे भवतु दोषपरत्वे वा भवतु हेत्वाभासस्य पंचविधत्वं विद्यते इति अत्र नैयायिकानां सूत्रकारानुयायिनां नास्ति कश्चित् विरोधः। एवञ्च तत्र प्रथमहेत्वाभासो भवति सभ्यविचारः। अनैकान्तिकः सभ्यविचार इति सूत्रकारैः प्रतिपादितम्। अर्थात साधारणाद्यन्यतमत्वं सभ्यविचारत्वम् इति मुक्तावलिकारैः हेत्वाभासान्तर्गत सभ्यविचारस्य लक्षणं तैः प्रतिपादितम्। तत्र साधारणाद्य अन्यतमनैकान्तिकत्वम् इति यत् लक्षणं सभ्यविचारस्य तैः प्रतिपादितम् एतेन ज्ञायते सभ्यविचारोऽपि त्रिविधः भवति। साधारण असाधारण अनुपसंहारी भेदात्। तत्र व्याप्ति अन्यन्याभाव घटितमपि व्याप्ति लक्षणं भवति, अत्यंताभाव घटिता अपि व्याप्ति भवति।
अत्यंताभाव घटितम व्याप्ति लक्षणम साध्याभावद आवृत्तित्वमिति। अन्योन्याभाव घटितम व्याप्ति लक्षणम भवति साध्यवदन्यावृत्तित्वमिति। अत्र यदि अन्योन्याभाव घटित व्याप्ति लक्षणम स्वीक्रियते तर्हि तत्पक्षे साधारण व्यभिचारस्य लक्षणं भवति साध्यवदन्य वृत्तिः साधारणः। यथा पर्वतो वन्यमान प्रमेयत्वात्, पर्वतो वन्यमान प्रमेयत्वात् इत्यत्र हेतुः व्यभिचारी हेतु भवति। यतोहि वन्यमदन्य जलहृदे प्रमेयत्वस्य विद्यमानत्वात्। कुतः इति चेत् प्रमेयत्वस्य केवलान्वयत्वात् सर्वत्र विद्यमानत्वं केवलान्वयत्वं भवति। तर्हि प्रमेयत्वं सर्वत्र एव विद्यते। अतः साध्यवदन्यवृत्तित्वं यद् व्यभिचारत्वम् इति साधारण व्यभिचारस्य यद् लक्षणम् अस्माभिः स्वीकृतं तल्लक्षणं प्रमेयत्वे संगच्छते। कुतः इति चेत् साध्यपदेन अत्र वह्निः गृह्यते। साध्यवद् वह्निमद् पर्वतः नाम वन्यमान पर्वतो भवति, तदन्य जलहृदः यथा भवति, तत्र जलहृदे प्रमेयत्वस्य विद्यमानत्वात् साध्यवदन्यवृत्तित्वस्य प्रमेयत्व हेतौ सत्वात् भवति प्रमेयत्व हेतु साधारण व्यभिचारी। अयं च व्यभिचारः अर्थात् इदं च व्यभिचार ज्ञानं साध्यवदन्य आवृत्तित्वात्मकं व्याप्ति ज्ञानं प्रतिबध्नाति। अर्थात साधारण व्यभिचार ज्ञानम साध्यवदन्य वृत्तित्व रूपम यद व्यभिचार ज्ञानम तद साध्यवदन्य आवृत्तित्व रूपम व्याप्ति ज्ञानम प्रतिबध्नाति। अर्थात अन्योन्याभाव घटित व्याप्ति लक्षणस्य प्रतिबंधकं भवति साध्यवदन्य वृत्तित्व रूपम साधारण व्यभिचार ज्ञानम। एवंच साध्याभावद आवृत्तित्व रूपम यद अत्यंताभाव घटित व्याप्ति लक्षणं भवति तम अभिप्रेत्य अत्रापि व्यभिचारस्य साधारण व्यभिचारस्य लक्षणं कर्तुं शक्यते साध्याभावद वृत्तित्वमेव। तत्रैव प्रमेयत्व हेतु साधारण व्यभिचारी भवति। कुतः इति चेत् साध्य वह्निः वन्यमान पर्वतः साध्याभाव वन्यभावः तादृश वन्यभाववान् जलहृदो भवति। तत्रापि प्रमेयत्वस्य विद्यमानत्वात् प्रमेयत्व हेतु व्यभिचारी। अर्थात साध्याभावद आवृत्तित्व रूप व्याप्ति लक्षणस्य व्याप्ति ज्ञानस्य प्रतिबंधकं भवति साध्याभावद वृत्तित्व रूप व्यभिचार ज्ञानम। एतेन ज्ञायते अन्योन्याभाव घटित व्याप्ति लक्षणं प्रति अन्योन्याभाव घटित व्यभिचार ज्ञानस्यैव प्रतिबंधकत्वम्, अत्यंताभाव घटित व्याप्ति लक्षणं प्रति अत्यंताभाव घटित व्यभिचार ज्ञानस्यैव प्रतिबंधकत्वम्। एवंच द्वितीय भेद भवति असाधारणः। साध्य असमानाधिकरण हेतुः यथा शब्दो नित्यः शब्दत्वात्। कारिकामुखेनापि तै लक्षणं कृतं तच्च अग्रे वक्ष्यते। अत्र इदमपि अवधातव्यं साध्य सामानाधिकरण्यं नाम हेतुव्यापक साध्य सामानाधिकरण्यम् इति यद् व्याप्ति लक्षणं विद्यते सा च व्याप्ति सिद्धांत व्याप्ति रूपा भवति। तस्य सिद्धांत व्याप्ति ज्ञानस्य प्रतिबंधको भवति असाधारण व्यभिचारः। साध्य असमानाधिकरण हेतुः असाधारण व्यभिचारः यथा शब्दो नित्यः शब्दत्वादिति। कारिकामुखेन लक्षणं कृतं जस्तुभयस्माद् व्यावृत्त च साधारणो मतः। अर्थात यह सपक्षेपि नास्ति विपक्षेपि नास्ति
पक्षमात्र वृत्तिर्भवति स असाधारणो भवति। अत्र शब्दो नित्यः शब्दत्वादिति कथनेन अत्र शब्दत्वं हेतु भवति, नित्यत्वं साध्यं भवति, शब्दः पक्ष भवति। अत्र साध्यं नित्यत्वं भवति, नित्यत्वस्य निश्चय कुत्र भवति? नित्यत्वस्य निश्चय आत्मनि भवति। आत्मा नित्यो भवति, नित्यत्वस्य निश्चय आकाशे भवति, आकाशं नित्यं भवति। अतः तत्र शब्दत्वस्य अविद्यमानत्वात् एवंच नित्यत्वाभावस्य निश्चय घटादौ विद्यते, तत्रापि शब्दत्वस्य विद्यमानत्वं नास्ति, परंतु शब्दत्वं केवलं शब्दरूपे पक्षे वर्तते इति कृत्वा शब्दत्व हेतुः असाधारण व्यभिचारी। परंतु शब्दो अनित्यः शब्दत्वात् इति यदि उच्यते तत्र असाधारण दोषः भवितुं नार्हति, अपितु तत्र असाधारण भ्रमः। कुतः चेत् नैयायिकानां मते तु शब्दस्य अनित्यत्वात्। शब्द अनित्यत्वे सूत्रकारेरुपि उक्तम् आदिमत्वात् ऐन्द्रियकत्वात् कृतकत्ववद् उपचाराच्च। अतः कंठतालाद्य अभिघातजन्यः शब्दः अनित्येन कारणेन उत्पद्यमानत्वात् कार्यमपि अनित्यमिति। अर्थात यत्र कार्यत्वं तत्र अनित्यत्वं, कार्यत्व अनित्यत्वयोः अस्ति अविनाभाव संबंधः। अतः साध्य असमानाधिकरणो हेतुः अत्र असाधारणस्य लक्षणं यद् उपपादितं तल्लक्षणमपि अत्र संगच्छते। शब्दः नित्यः शब्दत्वादित्यत्र साध्यस्य नित्यत्वस्य सामानाधिकरण्यं शब्दत्वे नास्ति इति कृत्वा यत्रत्र शब्दत्वं तत्रत्र नित्यत्वम् इति वक्तुं न शक्यते। शब्दत्वं शब्दे तिष्ठति, तत्र नित्यत्वं नास्ति। यतो हि नैयायिकानां मते तु शब्दस्य अनित्यत्वात्। अतः अयं हेतु शब्दत्व हेतुः असाधारण व्यभिचारी। तृतीय भेद विद्यते अनुपसंहारी। यत्र सर्वपक्षकं भवति केवलान्नैपक्षकं हेतुः अनुपसंहारी भवति। यथा सर्वं तुच्छं प्रमेयत्वात्, सर्वं अविधेयं प्रमेयत्वात् इत्यादि स्थले सर्वस्यैव पक्षीकरणात् प्रमेयत्वादि हेतुः भवति अनुपसंहारी। अनेन क्रमेण साधारणस्य असाधारणस्य अनुपसंहारिणः लक्षणम् उदाहरणं च मुक्तावलीकारैः स्वग्रन्थे उपस्थापितम्। कारिकामुखेन यदि अवलोक्यते तत्र ते उक्तम् आद्यः साधारणस्तु स्यात् असाधारणकोपरः तथैवानुपसंहारी त्रिधा अनेकान्तिको मतः। अर्थात साधारण असाधारण अनुपसंहारी भेदात् सभ्य विचार हेत्वाभासः त्रिविधो भवति। एतेन किं ज्ञायते? तस्य कारिकामुखेनापि लक्षणं वक्तव्यम्। यः सपक्षे विपक्षे च भवेत् साधारणस्तु सा इति। अर्थात सपक्षवृत्तित्वं विपक्षवृत्तित्व रूपं यो हेतु भवति, अर्थात सपक्षवृत्ति हेतुः विपक्षवृत्ति हेतुः साधारण सभ्य विचारो भवति। यथा अस्माभिः पूर्वं यदुक्तं तदेव अत्रापि उदाहरणमुखेन प्रस्तूयते। पर्वतो वह्निमान् प्रमेयत्वात्। अत्र वह्निः साध्य भवति, वह्नेः निश्चयो कुत्र भवति? अर्थात सपक्ष शब्देन निश्चित साध्यवान सपक्ष भवति। तर्हि वह्नेः निश्चय भवति महानुसादौ, तत्रापि प्रमेयत्वस्य विद्यमानत्वं विद्यते। निश्चित साध्याभाववान् विपक्ष भवति। वह्नेः अभावस्यापि निश्चय जलः विद्यते, तत्रापि प्रमेयत्वस्य विद्यमानत्वात् प्रमेयत्व हेतुः भवति
साधारण व्यभिचारी जस्तु उभयस्माद् व्यावृत्त च साधारणो मतः। उभयस्मात् नाम सपक्ष व्यावृत्तत्वे सति विपक्ष व्यावृत्तत्वे सति पक्षमात्र वृत्ति ही असाधारणः। अर्थात यो हेतु सपक्षेपि नास्ति विपक्षेपि नास्ति परंतु पक्षे च तिष्ठति तादृश हेतु असाधारणो भवति। यथा शब्दो नित्यः शब्दत्वात् नित्यत्वस्य निश्चयो विद्यते आकाशादौ तत्र शब्दत्वं नास्ति। शब्दत्व नित्यत्वस्य अभावस्य निश्चय विद्यते घटादौ तत्रापि शब्दत्वं नास्ति। शब्दमात्रवृत्ति शब्दत्वं भवति समवाय संबंधेन अतः शब्दत्व हेतु असाधारणः भवति। तथैवानुपसंहारी केवलान्नैपक्षका केवलान्नैपक्षकत्वम् अनुपसंहारित्वम् इति कारिकामुखेन विश्वनाथ पंचानन भट्टाचार्यैः तस्य लक्षणं कृतम्। एतेन ज्ञायते सर्वम् अभिधेयं प्रमेयत्वात् इत्यत्र सर्वस्यैव पक्षकत्वात् तादृश हेतुः प्रमेयत्व हेतुः अनुपसंहारी भवति। अनेन क्रमेण सभ्यविचारस्य त्रैविध्यत्वं मुक्तावलिकारै कारिकावलिकारैश्च विश्वनाथ पंचानन भट्टाचार्यैः उपपादितम्। तत्र द्वितीय हेत्वाभासो भवति विरुद्ध हेत्वाभासः। तत्र विरुद्ध हेत्वाभासस्य लक्षणं भवति साध्याभाव व्याप्ते हेतु विरुद्धः। अर्थात घटः नित्यः कार्यत्वात् अत्र साध्यपदेन नित्यत्वं गृह्यते। नित्यत्वस्य व्याप्ति कार्यत्व हेतु नास्ति अपितु साध्याभावस्य नित्यत्वाभावस्य अनित्यत्वस्य एव व्याप्ति कार्यत्वे भवति। यतो हि कार्यत्व अनित्यत्वयोः अविनाभाव संबंध विद्यते अतः साध्यस्य व्याप्तिर्नास्ति साध्या भावस्य एव व्याप्ति अवलोक्यते। अनित्यत्वस्य व्याप्ति एव कार्यत्वे हेतु अवलोक्यते अतः कार्यत्व हेतुः विरुद्ध हेतुः। अतः विरुद्ध हेत्वाभासान्तर्गतत्वेन इदमेव उदाहरणम् अस्माभिः धर्तुं शक्यते। शब्दो नित्यः कार्यत्वात् उतवा घटः नित्यः कार्यत्वात्। विरुद्धस्य कारिकामुखेन लक्षणम् उक्तं यत्र साध्यवती नैवास्ति सविरुद्धः उदाहृतः यत्र गोत्वादि साध्ये असत्वादिको भवेत्। अर्थात गोत्व अस्वत्वयोः परस्परं विरुद्धत्वात् अयं गौः अस्वत्वात् इत्यत्र अस्वत्व हेतुः विरुद्ध हेतु। कुतः चेत् गोत्वमत्र साध्यं भवति अस्वत्वं हेतु भवति। गोत्व अस्वत्वयोः परस्पर विरुद्ध धर्मत्वात् अयम् अस्वत्व हेतुः विरुद्ध हेतुः। तृतीय हेत्वाभास विद्यते असिद्धिः। असिद्धे लक्षणं प्रतिपादयति ग्रंथकार विश्वनाथः। अर्थात आश्रयासिद्ध्याद्यन्यतमत्वम् असिद्धत्वम्। एतेन ज्ञायते असिद्धे एकविधत्वं नास्ति अपितु आश्रयासिद्धि स्वरूपासिद्धि व्याप्यत्वासिद्धि भेदेन असिद्धे त्रैविध्यम्। तत्र प्रथम असिद्धि भवति आश्रयासिद्धि। पक्षे पक्षतावच्छेदकस्य अभावः आश्रयासिद्धि भवति। अर्थात पक्षे पक्षतावच्छेदकस्य यदि अभाव विद्यते तादृश हेतुः आश्रयासिद्धः भवति। तथा च कांचनमय पर्वतो वह्निमान् धूमात्। अत्र कांचनमयत्वात्मकस्य पक्षतावच्छेदकस्य पर्वते अविद्यमानत्वात् पक्षतावच्छेदकस्य अभावो भवति इति कृत्वा एतादृशम् उदाहरणम् आश्रयासिद्धे एव उदाहरणं भवितुम् अर्हति। कांचनमय पर्वतो वह्निमान् धूमादित्यत्र पक्ष भवति कांचनमय पर्वतः। पक्षे विशेषणीभूत धर्मः पक्षतावच्छेदको भवति। तर्हि कांचनमय पर्वते विशेषणीभूतो धर्मः कांचनमयत्वं भवति इति कृत्वा कांचनमयत्वस्य पर्वते असंभवात् अविद्यमानत्वात् कांचनमयत्वाभावान्
पक्षः पर्वतो भवति इति कृत्वा पक्षे पक्षतावच्छेदकस्य अभावः आश्रया सिद्धिः भवति। एवञ्च द्वितीया सिद्धिः भवति स्वरूपा सिद्धिः। हेत्वाभावान् पक्षः स्वरूपा सिद्धिः। यदि पक्षे हेतु नास्ति एतादृशा हेतुः स्वरूपा सिद्ध भवति। पक्षे हेत्वाभावान् पक्षः इत्यत्र पक्षे जो ही हेत्वभाव विद्यते तादृश हेतुः दुष्ट हेतु भवति, असिद्ध भवति, दोषस्तु असिद्धि भवति। यथा हृदो वन्यमान धूमात् इत्यत्र हृदरूप पक्षे धूमरूप हेतुः अविद्यमानत्वात् अत्र भवति हेत्वभावान् पक्षः धूमाभावान् हृदः एतादृशः लक्षणघटितं लक्ष्यं तु भवति स्वरूपा सिद्धि। अर्थात यस्मिन् पक्षे हेतुः विद्यमानता एव नास्ति तादृश हेतुः स्वरूपा सिद्धः। अतएव लक्षणमुक्तं हेत्वभावान् पक्षः स्वरूपा सिद्धः। तृतीया सिद्धि भवति व्याप्यत्वा सिद्धि। तत्र यद्यपि मुक्तावलिकारे तथा नोक्तं तथापि तर्कसंग्रह आदिषु दृश्यते सोपाधिक हेतु व्याप्यत्वा सिद्धः। अर्थात उपाधियुक्तः हेतु यदि भवति व्याप्यत्वा सिद्धो भवति। एतेन किं ज्ञायते? उपाधियुक्त हेतु व्याप्यत्वा सिद्ध भवति इति कथनेन आदौ उपाधेः स्वरूपं ज्ञातव्यं। तत्र उपाधेः लक्षणम् उक्तम् आचार्यैः साध्य व्यापकत्वे सति साधना व्यापकत्वम् उपाधिः। अर्थात साध्यवन्निष्ठ अत्यंताभाव अप्रतियोगित्वे सति साधनवन्निष्ठ अत्यंताभाव प्रतियोगित्वम् एव उपाधित्वम्। साध्य व्यापकत्वे सति साधना व्यापकत्वम्। पर्वतो धूमवान् वह्ने इत्यत्र आद्रेन्द्रन संयोगः उपाधि भवति। कुत इति चेत् यत्र तत्र वह्नि तत्र तत्र आद्रेन्द्रन संयोग इति वक्तुं न शक्यते। अतः साधनस्य अव्यापकत्वं संगच्छते। यथा अस्माभिः उच्यते यत्र तत्र धूमः तत्र तत्र वह्नि भवति इति धूमस्य व्याप्यत्वं वह्ने व्यापकत्वं तद्वत् अत्रापि यत्र तत्र वह्निः नाम पर्वतो धूमवान् वह्ने इत्यत्र यत्र तत्र वह्नि हेतुः तत्र तत्र आद्येन संयोग इति वक्तुं न शक्यते। परन्तु यत्र तत्र साध्यो धूमो विद्यते तत्र तत्र आद्येन संयोगोपि विद्यते। अतः यत्र तत्र साध्यं तत्र तत्र उपाधि भवति इति कृत्वा धूमस्य व्यापकत्वम् आद्येन संयोगे गच्छति। वह्नेश्च अव्यापकत्वम् आद्येन संयोगे गच्छति इति कृत्वा आद्येन संयोगस्य उपाधित्वं तादृश सोपाधिक हेतुः व्याप्यत्वा सिद्धो भवति। एवञ्च यदि परिष्कारः क्रियते तर्हि अत्र पर्वतो धूमवान् वह्ने इत्यत्र साध्य धूम भवति। धूमवत् पर्वतनिष्ठ अत्यंताभाव पदेन आद्यं संयोगाभाव ग्रहीतुं न शक्यते अपि तु घटाद्यभाव। तस्य अभावस्य प्रतियोगी घटः अप्रतियोगी आद्यं संयोग भवति। अतः धूमस्य व्यापकत्वम् आद्यं संयोगे गच्छति। एवञ्च वन्यधिकरणे अयुगलके आद्यं संयोगाभाव धर्तुं शक्यते। तस्य प्रतियोगित्वमेव आद्यं संयोगे गच्छति इति कृत्वा वह्ने अव्यापकत्वमपि आद्यं संयोगे अस्ति इति कृत्वा आद्यं संयोगस्य अत्र उपाधित्वं स्वीक्रियते। तथा च साध्य व्यापकत्वे सति साधना व्यापकत्वमिति उपाधिलक्षणम् अत्र आद्यं संयोगे संगच्छते। एवञ्च मुक्तावलिकारे हि उक्तं सोपाधिक हेतु व्याप्यत्वा सिद्ध इति तैः अत्र नैव उपस्थापितं। परन्तु तत्र तैः उक्तं साधना प्रसिद्धि साध्या प्रसिद्धि इत्याद्या अप्रसिद्धेरपि अत्र व्याप्यत्वा सिद्धौ अंतर्भावः।
एतेन ज्ञायते व्याप्यत्वा सिद्धि कुख्यौ तत्र आगच्छति साधना प्रसिद्धिरपि साध्या प्रसिद्धिरपि। तत्र साध्ये साध्यतावच्छेदकस्य अभावः साध्या प्रसिद्धि। यथा पर्वतो कांचनमय वह्निमान् धूमात्, वह्नि कांचनमय नैव भवति, वह्नौ कदापि कांचनमयत्वं नास्ति। तर्हि अत्र कांचनमय वह्नि साध्य भवति, साध्य विशेषणीभूतधर्म कांचनमयत्व, तादृश कांचनमयत्वं वह्नौ नास्ति इति कृत्वा इयं च साध्या प्रसिद्धि भवति। तथैव साधने साधनतावच्छेदकस्य अभावः साधना प्रसिद्धिर्भवति। साधनं यथा पर्वतो वह्निमान् कांचनमय धूमात्, धूमः कांचनमयो न भवति। अत्र हेतुः कांचनमय धूमः, हेतुः विशेषणीभूतधर्म कांचनमयत्वं धूमे नास्ति इति कृत्वा हेतुः हेतुतावच्छेदकस्य कांचनमयत्वस्य विरहात् इयं च साधना प्रसिद्धि। अनेन क्रमेण आचार्यैः विश्वनाथ पंचानन भट्टाचार्यैः असिद्धे त्रैविध्यं नाम आश्रयासिद्धि स्वरूपासिद्धि व्याप्यत्वा सिद्धिभेदात् असिद्धे त्रैविध्यं लक्षणम् उदाहरणं च अत्र उपस्थापितम्। चतुर्थहेत्वाभासो भवति सत्प्रतिपक्षः। दुष्टपरत्वे सत्प्रतिपक्षितत्वं, दोषपरत्वे सत्प्रतिपक्षः। ग्रंथांतरे सत्प्रतिपक्षस्य लक्षणं विद्यते। यस्य हेतोः साध्याभाव साधकं हेत्वन्तरं विद्यते स सत्प्रतिपक्षः। अर्थात हृदो वह्निमान् धूमात् एकः वादी प्रवदति, अपर वादी वदति हृदो वह्न्यभावान् जलात्। अत्र यस्य हेतो धूम हेतुः साध्यं भवति वह्नि, साध्याभाव वन्यभावः, तस्य वन्यभावस्य साधकं हेत्वन्तरं जलहेतु विद्यते इति कृत्वा जलहेतु अत्र प्रतिपक्षः। अपरं च जलहेतोः साध्यं भवति वन्यभावः, साध्याभावः वन्यभावाभावः नाम वह्नि, तस्य साधकं हेत्वन्तरं धूमहेतु विद्यते इति कृत्वा अयमपि सत्प्रतिपक्षः भवति। अतः प्रतिपक्षयुक्त हेतुः स्वसाध्य साधयितुं कदापि समर्थो नैव भवति। अतः लक्षणम् अत्र मुक्तावलीकारे उक्तं साध्याभाव व्याप्यवान् पक्षः सत्प्रतिपक्षः। अर्थात साध्याभाव व्याप्यवान् हृदो वह्निमान् धूमादित्यत्र साध्य वह्निः साध्याभाव वन्यभावः वन्यभाव व्याप्यवत् जलं भवति इति कृत्वा जलहेतु अत्र सत्प्रतिपक्षः। अतः जलहेतु अस्ति चेत् तर्हि धूमहेतुना वन्ये साधयितुं नैव शक्यते। धूमहेतु अस्ति इति कृत्वा जलहेतोः साध्यं वन्यभावस्य साधयितुं नैव शक्यते इति कृत्वा अत्र भवति साध्याभाव व्याप्यवान् पक्षः इति सत्प्रतिपक्षस्य लक्षणम् आचार्यैः अत्र परिष्कृतम्। अन्तिमहेत्वाभासो भवति बाधहेत्वाभासः। तस्य बाधहेत्वाभासस्य लक्षणं भवति साध्याभाववान् पक्षः बाधः, हृदो वह्निमान् धूमादित्यत्र भवति बाधः। हृदो वह्निमान् इति अनुमिति न भवति। अत्र साध्यपदेन वह्निः गृह्यते, साध्याभाव वन्यभावः, तादृश वन्यभाववान् हृदः इत्याकारक बाधो भवति। साध्याभाववान् पक्षः वन्यभाववान् हृदः, यतोहि अत्र हृदपक्षः वह्निः साध्यः धूमश्च हेतु भवति इति कृत्वा साध्याभाववान् वन्यभाववान् पक्षः हृदौ भवति इति कृत्वा अयं च हेत्वाभासः बाधहेत्वाभासः भवति। अनेन क्रमेण आचार्यैः हेत्वाभासस्य यत् पंचविधत्वं विद्यते तत्रापि सभ्यविचारस्य यत् त्रैविध्यम् असिद्धेरपि यत् त्रैविध्यं तत्सर्वम् अत्र सुनिपुणम् आचार्यैः उपस्थापितम्। सम्प्रति तु अवसरः विद्यते कस्य कीदृशं
प्रतिबंधकत्वं विद्यते। तत्र इदमेव अवधातव्यं, साधारण व्यभिचारः किं करोति, व्याप्ति ज्ञानं नाम अन्वय व्याप्ति ज्ञानं प्रतिबध्नाति। साधारण व्यभिचार ज्ञानस्य अन्वय व्याप्ते प्रतिबंधकत्वात् अन्वय व्याप्ति ज्ञानं प्रति साधारण व्यभिचार ज्ञानस्य प्रतिबंधकत्वं स्वीक्रियते नैयायिकैः। साध्य असमानाधिकरण हेतु रूपस्य असाधारण ग्रहस्य साध्य सामानाधिकरण्य रूप व्याप्ति ग्रहस्य नाम सिद्धांत व्याप्ति ग्रहस्य प्रतिबंधकत्वं नैयायिकैः स्वीक्रियते। अर्थात असाधारण व्यभिचार ज्ञानं सिद्धांत व्याप्ति ग्रहं प्रतिबध्नाति। व्यतिरेक व्याप्ति ज्ञानस्य प्रतिबंधकम अनुपसंहारी ज्ञानं भवति। साध्याभाव सामग्री ग्रहत्वेन अनुमितिं प्रतिबध्नाति विरुद्ध हेत्वाभास ज्ञानम। अर्थात आश्रयासिद्धेर ज्ञानं तु परामर्शस्य प्रतिबंधकं भवति। स्वरूपासिद्धेरपि व्याप्यत्वासिद्धेरपि परामर्शस्य प्रतिबंधकत्वम् अस्ति इति नैयायिकानाम् अभिमतम्। बाधस्तु साक्षादेव अनुमितेः प्रतिबंधको भवति। अर्थात बाधक ज्ञानम् अनुमितिं प्रतिबध्नाति। सत्प्रतिपक्षोऽपि अनुमितिं प्रतिबध्नाति। एतेन ज्ञायते बाधक ज्ञानस्य सत्प्रतिपक्ष ग्रहस्य च अनुमितेः प्रतिबंधकत्वम्। एवंच अत्र इदमपि अवधातव्यं, पंचविधेषु हेत्वाभासेषु के के हेत्वाभासः नित्या भवन्ति, के च अनित्या भवन्ति। एतत् प्रसंगे अस्माभिः इदं वक्तुं शक्यते तत्र असिद्धिहेत्वाभासः, स्वरूपासिद्धिहेत्वाभासः, आश्रयासिद्धिहेत्वाभासः, साध्याप्रसिद्धिहेत्वाभासश्च अनित्यदोषाः भवन्ति। एतद् अतिरिच्य सभ्यविचारः हेत्वाभासः नाम साधारण सभ्यविचारः, असाधारण सभ्यविचारः, बाधश्च साधारण असाधारण विरुद्ध बाधश्च इमे हेत्वाभासः सर्वदा नित्याः भवन्ति। स्वरूपासिद्धि आश्रयासिद्धि अनुपसंहारी च इमे अनित्या भवन्ति इति नैयायिकानां सिद्धान्तः विद्यते। अनेन क्रमेण अद्य तावत् अस्माभिः हेत्वाभास विषये यत् पूर्वं पाठितं तस्य जो हि अवशिष्ट भागः अवशिष्टः, तेषु अवशिष्ट भागेषु हेत्वाभासस्य यत् पंचविधत्वं विद्यते, अर्थात व्यभिचारः, विरोधः, असिद्धि, सत्प्रतिपक्षः, बाधश्च इति जे दोषपक्षे पंच हेत्वाभासाः सन्ति। एवंच सभ्यविचारः, विरुद्धः, असिद्धः, सत्प्रतिपक्षितः, बाधितश्च इति जे दुष्टपक्षे हेत्वाभासाः सन्ति तेषां पंचविधानां हेत्वाभासानां स्वरूपं यथायथम् अत्रैव उपस्थाप्य हेत्वाभासस्य कीदृशं ज्ञानं प्रति कीदृश हेत्वाभासस्य कथं प्रतिबंधकत्वं, तन्मध्ये व्याप्यत्वासिद्धिलक्षणे लक्षण उपक्रमे उपाधेः स्वरूपं, हेत्वाभासानां नित्यत्व अनित्यत्व विचारः, प्रतिबद्ध प्रतिबंधक भाव विचारश्च अत्र उपस्थाप्य अत्रैव विरमामि। धन्यवादः। नमो नमः।